पयो दिव्यन्तरिक्षपयो धाः पशुपति प्रतिशः सन्तु मयम् पयस्नानं समर्पयामि भगवते श्री शामदास शिवाय नमः। पुनः शुद्धोदकस्नानम् ओम शुद्धबालः सर्वशुद्धबालो मणिबालः अश्विनः श्वेतः श्वेताक्षोरुणशेरुद्राय पशुपतये कर्णाजामा अवतारोद्रा नवो रूपाः पाजन्याः दधि स्नानं रावणो अकारिकां जिष्णो दस्तवाजिनः सुरभीनो मुखाकरत्प्राणावायुं कृतारिकता दधि स्नानं समर्पयामि भगवते श्री सदाशिवाय नमः। ब्रह्ममुरारिसुरार्जितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदोऽख्यविनाशनलिङ्गं तत्प्रणमामि सदा।